नमस्कार। श्री गणेश स्तोत्राणी गायक और संगीतकार हैं श्री बी कृष्णन। ओम श्री गणेशाय नमः। ओम श्री गणेशाय नमः। ओम श्री गणेशाय नमः। ओम श्री गणेशाय नमः। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजं। गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजं। मूषिकवाहनमोदकहस्त चामरकर्णविलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायकपाद नमस्ते। मूषिकवाहनमोदकहस्त चामरकर्णविलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायकपाद नमस्ते। अगजानन पद्मार्कं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। अगजानन पद्मार्कं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः। धूमकेतुः गणाध्यक्षः बालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः। धूमकेतुः गणाध्यक्षः बालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो
हेरम्बः स्कन्दपूर्वजः। षोडश नामानि एतानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। षोडश नामानि एतानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुः कामार्थसिद्धये। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं एकदन्तं द्वितीयकं प्रथमं वक्रतुण्डं एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं षष्ठं विकटमेव च लम्बोदरं पञ्चमं षष्ठं विकटमेव च सप्तमं विघ्नराजं धूम्रवर्णं तथाष्टमं सप्तमं विघ्नराजं धूम्रवर्णं तथाष्टमं नवमं पालचन्द्रं च दशमं तु विनायकं नवमं पालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं गजाननम् एकादशं गणपतिं द्वादशं गजाननम् द्वादश नामानि एतानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं द्वादश नामानि एतानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिम्
जपेत् गणपतिस्तोत्रम् षड्भिर्मासैः फलं लभेत्। जपेत् गणपतिस्तोत्रम् षड्भिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्रह्मणानां च लिखित्वा यः समर्पयेत्। अष्टानां ब्रह्मणानां च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। गणेशाय नमः। ॐ श्री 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 गणेशाय नमः।